सौभाग्य अष्टोत्तरशतनामस्तोत्रम्। त्रिपुरारहस्ये माहात्म्यखण्डत्ल दत्तात्रेय परशुराम संवादम्। परशुराम उवाच। अष्टोत्तरशतं नाम्नां श्रीदेव्या यत्प्रसादतः कामः सम्प्राप्तवान् लोके सौभाग्यं सर्वमोहनं। सौभाग्यविद्यावर्णानाम् उद्धारो यत्र संस्थितः तन्ममाचक्ष्व भगवन् कृपया मयि सेवके। निशम्यैवं भार्गवोक्तिं दत्तात्रेयो दयानिधिः प्रोवाच भार्गवं रामं मधुराक्षरपूर्वकं। शृणु भार्गव यत्पृष्टं नाम्नाम् अष्टोत्तरं शतं। श्रीविद्यावर्णरत्नानां निधानम् इव संस्थितं। श्रीदेव्या बहुधा सन्ति नामानि शृणु भार्गव। सहस्रशतसङ्ख्यानि पुराणेषु आगमेषु च तेषु सारतमं ह्येतत्सौभाग्याष्टोत्तरं शतं। यदुवाच शिवः पूर्वं भवान्यै बहुधार्थितः। सौभाग्याष्टोत्तरशतनामस्तोत्रस्य भार्गव ऋषिरुक्तः शिवः छन्दो अनुष्टुप् श्रीललिताम्बिका। देवता विन्यसेत् कूटत्रयेणावर्त्य सर्वतः। ध्यात्वा सम्पूज्य मनसा स्तोत्रम् एतत् उदीरयेत्। ॐ ऐं ह्रीं श्रीं कामेश्वरी कामशक्तिः कामसौभाग्यदायिनी। कामरूपा कामकला कामिनी कमलासना। कमला कल्पनाहीना कमनीयकलावती। कमला भारती सेव्या कल्पिताशेषसंस्थितिः। अनुत्तरा अनघा अनन्ता अद्भुतरूपा अनलोद्भवा। अतिलोकचरित्रा अतिसुन्दरी अतिशुभप्रदा। अघहन्त्री अतिविस्तारा अर्चनतुष्टा अमितप्रभा। एकरूपा एकवीरा एकनाथा एकान्तार्चनप्रिया। एकी एकभावतुष्टा एकरसा एकान्तजनप्रिया। एधमानप्रभा एधद्भक्तपातकनाशिनी। एलामोदलसन्मुखी एनोद्रिशक्रायुधस्थितिः। ईहाशून्या ईप्सिता ईशादिसेव्या ईशानवराङ्गना। ईश्वराज्ञापिका ईकारभाव्या ईप्सितफलप्रदा। ईशाना ईतिहरा ईक्षा ईषदरुणाक्षी। ईश्वरेश्वरी। ललिता ललनारूपा लयहीना लसत्तनुः। लयसर्वा लयक्षोणिर्लयकर्त्री लयात्मिका। लघिमा लघुमध्याढ्या ललमाना लघुद्रुता। हयारूढा हतामित्रा हरकान्ता हरिस्तुता। हयग्रीवेष्टदा हालाप्रिया हर्षसमुद्धता। हर्षणा हल्लकाभाङ्गी हस्त्यन्तैश्वर्यदायिनी। हलहस्तार्चितपदा हविर्दानप्रसादिनी। रामा रामार्चिता राज्ञी रम्या रवमयी रतिः। रक्षिणी रमणी राका रमणी मण्डलप्रिया। रक्षिताखिललोकेशा रक्षोगणनिषूदिनी। अम्बा अन्तकारिणी अम्भोजप्रिया अन्तकभयङ्करी। अम्बुरूपा अम्बुजकरा अम्बुजजातवरप्रदा। अन्तःपूजाप्रिया अन्तःस्वरूपिणी अन्तर्वचोमयी। अन्तकारातिवामाङ्कस्थिता अन्तःसुखरूपिणी। सर्वज्ञा सर्वगा सारा समा समसुखा सती। सन्ततिः सन्तता सोमा सर्वा साङ्ख्या सनातनी। श्रीं ह्रीं ऐं ॐ। एतत्ते कथितं रामनाम्नाम् अष्टोत्तरं शतम्। अतिगोप्यम् इदं नाम्नः सर्वतः सारम् उद्धृतम्। एतस्य सदृशं स्तोत्रं त्रिषु लोकेषु दुर्लभम्। अप्रकाश्यम् अभक्तानां पुरतो देवताद्विषाम्। एतत् सदाशिवो नित्यं पठत्यन्ये हरादयः। एतद्भावत्कन्दर्पस्त्रैलोक्यं जयति क्षणात्। सौभाग्याष्टोत्तरशतनामस्तोत्रं मनोहरं। यस्त्रिसन्ध्यं पठेन्नित्यं न तस्य भुवि दुर्लभम्। श्रीविद्यावासनवताम् एतदावश्यकं मतम्। सकृदेतत्प्रपठतां नान्यत्कर्म विलुप्यते। अपठित्वा स्तोत्रम् इदं नित्यं नैमित्तिकं कृतं। व्यर्थी भवति नग्नेन कृतं कर्म यथा तथा। सहस्रनामपाठादशक्तस्त्वेतदुदीरयेत्। सहस्रनामपाठस्य फलं शतगुणं भवेत्। सहस्रधा पठित्वा तु वीक्षणान्नाशयेद्रिपून्। सुवासिनीर्ब्राह्मणान् वा भोजयेद्यस्तु नामभिः। यश्च पुष्पैः फलैर्वापि पूजयेत् प्रतिनामभिः। चक्रराजे अथवा अन्यत्र सवसेत् श्रीपुरे चिरम्। यः सदा आवर्तयन्नास्ते नामाष्टशतम् उत्तमम्। तस्य श्रीललिता राज्ञी प्रसन्ना वाञ्छितप्रदा।